शिवो महेश्वरः शंभु पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपरदीनीललोहितः शंकरशूलपाणिश्च खट्वांगी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथ श्रीकंठो भक्तवत्सलः भवस्सर्वस्त्रिलोकेशः शितिकंठः शिवाप्रियः उग्रः कपाली कामारी रंधकासुरसूदनः गंगाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलाशवासी कवची कठोरः त्रिपुरांतकः वृषांको वृषभारूढो भस्मोद्धूलित विग्रह सामप्रिय स्वरमयस् त्रयमूर्तिरनीश्वरः सर्वज्ञ परमात्मा च सोम सूर्याग्निलोचनः सहस्रपान अपवर्ग प्रदोनंतस
तारकः परमेश्वरः अपवर्गः प्रदोनन्तस् तारकः परमेश्वरः अपवर्गः प्रदोनन्तस् तारकः परमेश्वरः।